நாராயணீம் தசக்கம் நைன்ட்டி சவன் மாத்திரம் सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द भिन्नरूपं भवति हि भुवने हीनमत्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वलतिरिति सुखं कर्म चाहारभेता यदि ग त्वत्परं तत्तु सर्वं प्राहुर्नैर्पुण्यनिष्टं तदनुभजनतो मङ्क्षुसितो भवेयम् न्यस्तचित्तसुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तै सेव्यमानानपि चरितचरान् आश्रयन् पुण्यदेशान् तस्य विप्रेमृकादिष्वपि च सममधिः मुच्यमानावमान स्पर्तासूयादिदोषः सततमखिल भूदेषु सम्पूजये त्वा त्वद्भावो यावतेषु स्फुरदिनविशतं तावदेवं ह्युपरस्तिं कुर्वन्नैकात्म्यबोधे झडिति विकसति त्वन्मयोहं चरेयं त्व कर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशक तस्मात् सर्वात्मनैव प्रदिशममविभो भक्तिमार्गं मनोज्ञम् तञ्चैनं चैनं योगं द्रटयितुमयि मे सात्यमारोग्यमायुः तिष्ठ्या तत्रापि सेव्यं तव चरणमहो पेषजायेव दुःख मार्कण्डेयो हि पूर्वं कनकनिगतिः द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वां तव पडनिवहैः मासमृत्युम् मार्कण्डेयचिरायुः स खलु पुनरभि त्वत्परः पुष्पपत्रा धीरे निन्ये तपस्यन् अतुलसुकरदिः षट् तु देवेन्द्रः मस्तं सुरयुवधिमरुन्मन्मदैर्मोहयिष्यन् योगोष्मप्लुष्यमानैः न तु पुनरशकत् त्वज्जनं निर्जयेत्कः इत्या नारायणाख्यः त्वमदनरसगः प्राप्तवानस्य पार्श्वं तुष्ट्यातोमानः स तु विविधवरैः लोपितो नानुमेने द्रष्टुं मायां द्वतीयं किल पुनरवृणोत् भक्तितृप्तान्तरात्मा माया दुःखान् तदपि मृकयते नूनमाश्चर्य हे तो हो या देय्याशुवादाकलदल तोयपूर्णादिकूर्नत् सप्ता नोराशिमग्ने जगदि स तु जले दीनप्रैचिष्टदूरे वडतलशयनं कञ्चिताश्चर्यपालं त्वामेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकम् पृष्ट्वा त्वां हृष्टरो मा त्वरिदमभिकदः स्प्रष्टु मुनीन्द्रः श्वासेनादर्निविष्टग पुनरिकसकलं भूयो भूयोऽविश्वासवादैः बहिरनुपतितो वीक्षितस्त्वत्कडाक्षैः मोदाताश्लेष्टुकामग त्वयि बिहितधनौ स्वाश्रमे प्राक्वदासीत् पौर्यासार्थं तदग्रे पुरभितदकदः त्वत्प्रियप्रेक्षणाति सित्तानेवास्य तत्त्वा सवयमयमजरामृत्युदादीन् कदोऽभूत् एवं त्वत्सेवयैव स्मररि पुरभि स प्रीयते येन तस्मान् मूर्तित्रय्यात्मकस्त्वं ननु सकलनीयन्ते दिसव्यक्तमासीत् त्र्यंशेस्मिन् <Sessizia> सत् त्यलोके विधिहरिपुरपिन्मन्दिरान्यूर्ध्वूर्ध्वं तेप्योऽप्यूर्ध्वं तु माया विकृतिविरगितोपादि वैकुण्ठलोकः तत्र त्वं कारणां पश्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्मा त्वयात्मा भवनपुरपते पाहि मां सर्वरोगात् सर्वत्र गोविन्द नाम सङ्गीर्तनं गोविन्दा गो